ॐ नमः शिवाय शिवस्तुति रुद्राय क्षितिकण्ठाय स्वरूपाय सुवर्चसे कपदिने करालाय हरिक्ष्णे वरदाय च तृष्णकृष्णे दशभिते देवानामधिपाय च हे नारीनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधाय उत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रसे उष्णीषिणे पशुहस्ताय पाशिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सेनान्ये माध्यमाय च महात्मने चाय सर्वङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथ्वी कृत्तिवासे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय नम्पकाय हराय च क्रोधनाया नृशंसाय बाहुशालिने दण्डदिने रुक्ततपसे तथैव सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दर्शिने पिनाकिनं महादेवं महायोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुराग्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां दातारं धरणीधरं। ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरम्